श्रीगुरुभ्यो नमः। हरिः ओम् ओम् आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वे ऋषसो दुहानाः इन्द्रो यज्वने बृणते च शिक्षति उपेद्दधाति न स्वं मुषायति भूयो भूयो रजिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधादिते वयुं न ता न शान्ति न दभाति तस्करः नैना अमित्रो व्यधिरादधर्षति देवाग्श्चयाभिर्यजते ददाति च योगिताभिः स च ते गोपतिः सह न ता अर्वा रेणुककाटो अश्नुते न सद्गुस्कृतत्रमुपयन्ति ता अभि उरुगायमभयन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छाद् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामि धृदा मनसा चिदिन्द्रम् यूयं गावो मे दयथा कृशञ्चित् अश्लीलं चित्कृणुधा सुप्रतीकम् भद्रं गृहं कृणुध भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजावती सूयवसगुं रिषन्तीः शुद्धा अपःसुप्रपाणे पिबन्तीः मा वस्ते न इषतमाघशगुंसः परिवो हेति रुद्रस्य वृञ्ज्यात् उपेदमुपवर्चनम् आसुगोषुपपृच्यताम् उपर्षभस्य रेतसी उपेन्द्र तव वीर्ये ॐ शान्ति शान्ति शान्तिः ॐ।